ओम नमो भगवते वासुदेवाय। दशकम् 71 केशिवधवम् व्योमासुरवधवम्। यत्नेषु सर्वेष्वपि नावकेशी केशी संप्राप्तवान् सिन्धुजवाजिरूपा गन्धर्वतामेषगतोऽभिरुक्षैः नादैः समुद्वेजितसर्वलोका भवद्विलोकावथिगोपवाटीं प्रमर्द्य पापः पुनरापतत्वाम्। तार्च्यार्पिताङ्घ्रेस्तव तार्च्य एषा चिक्षेपवक्षो भुवि नाम पादम् भृगो पदाघातकथां निशम्य स्वेनाभिशक्यं तदितीव मोहाल् प्रवञ्जयन्नस्य खुराञ्जलं द्राक् अमुं च चिक्षेपिथ दूरदूरम् समूर्च्छितोऽभिज्ञतिमूर्च्छितेन क्रोधोष्मणा खादितुमादृतस्त्वाम् त्वं वाह दण्डे कृतधीश्च वाहादण्डं यथा तस्य मुखे तदानीम् तद्वृद्धिरुद्धश्वसनो गतासु सप्तीभवन्नप्ययमैक्यमागाल् आलम्भमात्रेण पशोऽसुराणां प्रसादगे नूत्नैवाश्वमेधे कृते त्वया हरिशमशाल सुरेन्द्रा त्वां तुष्टुः केशवनामधेयम्। कंसायते शौर्यसुतत्वमुक्त्वा तं तत्त्वधूत्कं प्रतिरुध्य वाचा प्राप्तेन केशिक्षपणावसाने श्रीनारदेन त्वमभिष्टुतो भू कदापि गोपैः सह काननान्ते निलायनक्रीडनलोलुपं त्वाम् मयात्मजः प्राप दुरन्तमायो व्योमोभिथो व्योमचरोपरोधी सचोरपालायितवल्लवेषु चोरायितो गोपशिशून् पशूंश्च गुहासु कृत्वा पिदधे शिलाभि त्वया च बुद्ध्वा परिमर्दितो भूल् एवं विधैश्चाल्भुतकेलिभेदैः आनन्दमूर्च्छाम् अतुलां व्रजस्य पदे पदे नूतनयन्नसीमां परात्मरूपिं पवनेश पाया। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्दा।